श्रीश्यामलाकवचं श्रीदेवीवाचा साधु साधु महादेव कथयस्वमहेश्वर येन सम्पत्विधानेन साधकानां जयप्रदं विना जपं विना होमं विना मन्त्रं विनानुतिं यस्य स्मरणमात्रेण साधको धरणीपतिः के भैरव उवाच शृणु देवि प्रमक्ष्यामि मातङ्गीकवचं परं गोपनीयं प्रयत्नेन मौनेन जपमाचरे मातङ्गीकवचं दिव्यम् सर्वरक्षाकरं नृणां कवित्वं च महत्त्वं च गजावाजिसुतादयः शुभदं सुखदं नित्यमणिमादिप्रदायकं ब्रह्मविष्णुमहेशानां तेषामाद्या महेश्वरी श्लोकाथ श्लोकमेक यस्तु सम्यक पठे तस्य तस्ते सदैवास्ते राज्यलक्ष्मीर्न संचय साधक श्यामलायन कमलासन संस्थि योनिमुद्रा करे बद्वा शक्तिध्यानपरायणः ध्यानपरायणः कवचन्तु पठेद्यस्तु तस्य स्युः सर्वसम्पदग पुत्रपौत्रादिसम्पत्तिरन्ते मुक्तिश्च शाश्वती ब्रह्मरान्द्रो सदापाया ललाटं रक्षतां नित्यं कदम्बेशी सदा मम भ्रुवौपायच्छसु पायच्छ सुमुखी। नेत्रे च वैणिकी वीणावती नासिकाञ्च मुखं रक्षतु मन्त्रिणी सङ्गीतयोगिनी दन्तान् अव्यादोष्ठौ शुकप्रिया ुकं पातु मेष्याम जिह्वां महेश्वरी कर्णौ देवी स्तनौ काली पातु कात्यायनी कात्यायनीमुखम् नीपप्रिया सदा रक्षेदुदरं मम सर्वदा प्रियङ्करे प्रियव्यापी नाभिं रक्षतु मुद्रिणी कन्धौ रक्षतु शर्वाणि भुजौ मे पातु मोहिनी कटिं पातु प्रधानेशी पातु पादौ च पुष्पिणि आ पादमस्तकं श्याम पूर्वे रक्षतु पुष्टिदा उत्तरे त्रिपुरारक्षेत् विद्या रक्षतु पश्चिमे विजया दक्षिणे पातु मेधा रक्षतु चानले प्राज्ञा रक्षतु नैरुत्यां वायव्यां शुभलक्षणा ईशान्यां रक्षता देवी मातंगे शुभकारिणी ऊर्ध्वं पातु सदा देवी देवानां हितकारिणी त्या वासुकी विश्वरूपिणी रूपिणी अकार आदि क्षकारान्ता मातृकारूप धारि ब्राह्मी मुखं रक्षतु सर्वदा कवर्गस्थातु महेशी पातोदक्षभुजं तथा च कौमारी पायान्मे वामकं भुजं दक्षपादं समाश्रित्य तवर्गं पातु वैष्णवी तवर्गजन्मावारागी पायान्मे वामपादकं तथापवर्गजेन्द्राणी पार्श्वादीन् पातु सर्वदा यवर्गस्थातु तो चा मुंडा ऋत्तोर्मूले च मे तथा हृदादिपाणी पादांत जठरानन संज्ञिकं चंडिका च शवर्गस्था रक्षता मम सर्वदा विशुद्धं कंठमूलं तु रक्षता षोडशस्वरा ककारादि ठकारांता द्वादशार्णं हृदाम्बुजं मणिपूरं गाधिपान्थ दशवर्णस्वरूपिणी स्वाधिष्ठानन्तु षट्पत्रं वादिलान्तस्वरूपिणी वादिशान्तस्वरूपा व्यान् मूलाधारं चतुर्दलं हंक्षार्णमाज्ञाद्विदळं भ्रुवोर्मध्यं सदावतु अकारादिक्षकारान्त मातृका बीजरूपिणी मातङ्गी मां सदा रक्षेत् आपादतलमस्तकम् इमं मन्त्रं समुद्धार्य धारयेद्वामके भुजे कण्ठे वा धारयेद्यस्तु स देवो महेश्वरः तं दृष्ट्वा देवताः सर्वाः प्रणमन्ति सुदूरतः तस्य तेजः प्रभावेन सम्यग् गन्तुं न शक्यते इन्द्रादीनां लभेत् सत्यं भूपतिर्वशगो भवे माक्सिद्धिर्ज्ञायते तस्य सिद्धयः अज्ञात्वा कवचं देव्याः श्यामलाम्यो जपे अस्यावश्यन्तु सा देवी योगिनी भक्षये तनुम् इह लोके सदा दुःखम् अतो दुःखी भविष्यति सदा मोहो मन्त्रसिद्धिर्न विद्यते गुरुपादौ नमस्कृत्य यथा मन्त्रं भवेत् सुधीः तथा तु सफल गुरसेया नृपो भूता पठेन्मुक्त भविष्य बोधशिष्याजनाय सुरी निंदय कुशीलाय शक्तिंसापराय चो ददा न सिद्येत मातंगी कवचंशम दे सर्वदा भद्रे प्राणैः कण्टगतैरपि गोप्याद्गोप्यतरं गोप्यं गुह्याद्गुह्यतमं महत् दद्याद्गुरुः सुशिष्याय गुरुभक्तिपराय च शिवे नष्टे गुरुस्त्राता गुरौ नष्टेन कश्चन इति श्रीशक्तितन्त्रमहार्णवे श्रीश्यामलाकवच माणिक्यवीणामुफला नयन्तीं मदालसामञ्जुलवाग्विलासं माघेन्द्रनीलत्युतिकोमलाङ्गी माँग मातङ्गकन्यां मनसा स्मरामि चतुर्भुजे चन्द्रकलावतंसे ॐ श्रीमात्रे